ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पद आनशृण्वन्नोतिभिस्सीदसादनम् ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्र्यवतु। श्रीमहासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते रुद्राय। ॐ श्रीमात्रे नमः। अधातः पञ्चाङ्गरुद्राणां न्यासपूर्वकं जपहोमार्चनाभिषेकविधिं व्याख्यास्यामः। हरिः ॐ। ओङ्कारमन्त्रसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तस्मै ओङ्काराय नमो नमः। नमस्ते देवदेवेश नमस्ते परमेश्वर नमस्ते वृषभारूढनकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ नमस्ते रुद्रमन्यव उतोतैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः। यात इषः शिवतमा शिवं बभूवते धनुः शिवा शरव्या यातवतया नो रुद्रनुडया। ॐ नमो भगवते रुद्राय। नम ॐ पूर्वाङ्गरुद्राय नमः। महादेवं महात्मानं महापातकनाशनं महापापहरं वन्दे मकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ निधनपतये नमः। निधनपदान्तिकाय नमः। ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः। हिरण्याय नमः हिरण्यलिङ्गाय नमः। सुवर्णाय नमः सुवर्णलिङ्गाय नमः। दिव्याय नमः दिव्यलिङ्गाय नमः। भवाय नमः भवलिङ्गाय नमः। सर्वाय नमः सर्वलिङ्गाय नमः। शिवाय नमः शिवलिङ्गाय नमः। ज्वलाय नमः ज्वललिङ्गाय नमः। आत्माय नमः आत्मलिङ्गाय नमः। परमाय नमः परमलिङ्गाय नमः। एतत् सोमस्य सूर्यस्य सर्वलिङ्गग्स्थापयति पाणिमन्त्रं पवित्रम्। ॐ नमो भगवते रुद्राय। मम ॐ दक्षिणाङ्गरुद्राय नमः। शिवं शान्तं जगन्नाथं लोकानुग्रहकारणं शिवमेकं परं वन्दे शिकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ सिं अपयुतु मृत्युरमृतन्न आगन्वैवस्वतो नो अभयं कृणोतु। पर्णं वनस्पतेरिवाभिनस्सीयता गुम्रयः सचतान्नस्य श्रीपतिः। ॐ नमो भगवते रुद्राय। सिं ॐ पश्चिमाङ्गरुद्राय नमः। वाहनं वृषभो यस्य वासुकी कण्ठभूषणं वामे शक्तिधरं वन्दे वकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ वां प्राणानां ग्रन्थिरसिरुद्रो मा विशान्तकः तेनान्नेन आप्यायस्व। नमो रुद्राय विष्णवे मृत्युर्मे पाहि। ॐ नमो भगवते रुद्राय। वां ॐ उत्तराङ्गरुद्राय नमः। यत्र कुत्रस्त्य तं देवं सर्वव्यापिनमीश्वरं यल्लिङ्गं पूजयेन्नित्यं यकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ यं यो रुद्रो अग्नौ यो अप्सु यवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु। ॐ नमो भगवते रुद्राय। यं ॐ ऊर्ध्वाङ्गरुद्राय नमः। ॐ भूर्भुवस्सुवः ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। संवर्ताग्नितटिप्रदीप्तकनकप्रस्पद्धितेजोमयं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अद्देन्दुद्दितिलोलपिङ्गलजटाभारप्रबद्धोरगं वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः। ॐ नमो भगवते रुद्राय। नम ॐ पूर्वमुखाय नमः। ॐ भूर्भुवस्सुवः ॐ अघोरेभ्योऽधघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। कालभ्रभ्रभराञ्जनद्युतिनिपं व्यावृत्तपिङ्गेक्षणं कर्णोद्भासितभोगिमस्तकमणिप्रोद्गीर्णदं शाङ्कुरं सर्पप्रोतकपालसुक्तिसकलव्याकीर्णसच्चेकरं वन्दे दक्षिणमीश्वरस्य कुटिलभ्रूभङ्गरौद्रं मुखम्। ॐ नमो भगवते रुद्राय। मम ॐ दक्षिणमुखाय नमः। ॐ भूर्भुवस्सुवः
ॐ सिं सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाथि भवे भवस्व मां भवोद्भवाय नमः प्रालेयाचलमिन्दुकुन्दधवलं गोक्षीरफेनप्रभं भस्माभ्यक्तमनङ्गदेहदहनज्वालावलीलोचनं ब्रह्मेन्द्राधिमरुद्गणैस्तुतिपदैरभ्यर्चितं योगिभिः वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमम् ॐ नमो भगवते रुद्राय सिं ॐ पश्चिममुखाय नमः ॐ भूर्भुवस्सुवः ॐ वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः गौरं कुङ्कुमपङ्किलं शिथिलकं व्यापाण्डुगण्डस्थलं भ्रूविक्षेपकटाक्षवीक्षणसंसक्तकरुणोत्पलं स्निग्धं बिम्बपलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे पूर्णशशाङ्कमण्डलनिभं वक्त्रं हरस्योत्तरम् ॐ नमो भगवते रुद्राय वां ॐ उत्तरमुखाय नमः ॐ भूर्भुवस्सुवः ॐ यं ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो व्यक्ताव्यक्तगुणेतरं परतरं षट्त्रिंशतत्त्वात्मकं तस्मादुत्तमतत्त्वमक्षरमिति ध्येयं सदा योगिभिः ओङ्कारादिसमस्तमन्त्रजनकं सूक्ष्मादिसूक्ष्मं परं शान्तं पञ्चममीश्वरस्य वदनं खव्यापि तेजोमयम् ॐ नमो भगवते रुद्राय यं ॐ ऊर्ध्वमुखाय नमः पूर्वे पशुपतिः पातु दक्षिणे पातु शङ्करः पश्चिमे पातु विश्वेशो नीलकण्ठस्तदोत्तरे ऐशान्यां पातु मां सर्वह्याग्नेयां पार्वतीपतिः नैऋत्यां पातु मां रुद्रो वायुव्यां नीललोहितः ऊर्ध्वे त्रिलोचनः पातु अधरायां महेश्वरः एताभ्यो दशदिग्भ्यस्तु सर्वतः पातु शङ्करः नारुद्रो रुद्रमच्छयेतु न्यासपूर्वकं जपहोमार्चनाभिषेकविधिं व्याख्यास्यामः या ते रुद्रशिवातनूरघोरा पापकाशिनीं तया नस्तनुभासन्तमया गिरिशन्ताभिशाकसीः शिखायै नमः अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधिं तेषागुं सहस्रयोजने वदन्वानि तन्मसीं शिरसे नमः सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषागुं सहस्रयोजने वदन्वानि तन्मसीं ललाटाय नमः अगुंसस्सुषिषद्वसुरन्तरिक्षसद्दोता वेदिशदतिर्धुरो न सतो नुसद्वरसदुतसब्जोमसदब्जागोजारुतजा अद्रिजारुतं बृहतो भ्रुवोर्मध्याय नमः त्र्यम्बकय्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतातु नेत्राभ्यां नमः नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सोऽध्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च कर्णाभ्यां नमः मानस्तोकेतनये मान आयुषिमानो गोषुमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो बलीर्हविष्मन्तो नमसा विधेमते नासिकाभ्यां नमः अवतत्यधनुस्त्वगुं सहस्राक्षशतेषुधे निशीर्यशल्याणां मुखा शिवो नः सुमना भवां मुखाय नमः नीलग्रीवासितिकण्ठाः सर्वा अधः क्षमाचराः तेषागुं सहस्रयोजने वधन्वानि तन्मसीं कण्ठाय नमः नीलग्रीवासितिकण्ठादिवगुं रुद्रा उपसृताः तेषागुं सहस्रयोजने वदन्वानि तन्मसीं उपकण्ठाय नमः नमस्ते अस्त्वायुधाय नातताय दृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने बाहुभ्यां नमः या ते हेतिर्मीडष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजाम् उपबाहुभ्यां नमः परिनो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरामगवद्यस्तनुष्वमीड्वस्तोकाय तनयाय मृडया मणिबन्धाभ्यां नमः
ये तीर्दानि प्रसरन्तु शुकावन्तो निशङ्किनः तेषागुं सहस्रयोजने वदन्वानि तन्मसि अस्ताभ्या नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः अङ्गुष्ठाभ्या नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः तर्जनेभ्यः नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः मध्यमाभ्या नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात् अनामिकाभ्या नमः ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो कनिष्ठिकाभ्या नमः नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतयेऽम्बिकापतये उमापतये पशुपतये नमो नमः करतलकरपृष्ठाभ्या नमः नमो वक्किरिकेभ्यो देवानागुं हृदयेभ्यः हृदयाय नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमः पृष्ठाय नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमः कक्षाभ्या नमः नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमः पार्श्वाभ्या नमः विद्यं धनुःकवर्धिनो विशल्यो बाणवागुम् उत अनेसन्नस्येषव आबुरस्य निषङ्गतिः जठराय नमः हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधारपृथिवीं ध्यामुते मां कस्मै देवाय हविषा विधेम नाभ्यै नमः मेरुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्यं वसान आचर पिनाकं बिभ्रदागहीं कट्यै नमः ये भूतानामधिपतयो विशिखाशक्कवर्धिनः तेषागुं सहस्रयोजने वदन्वानि तन्मसि गुह्याय नमः ये अन्नेषु विद्यन्ति पात्रेषु विवतो जनानु तेषागुं सहस्रयोजने वदन्वानि तन्मसि अण्डाभ्या नमः सचिराजातवेद अक्षरं परमं पदं वेदानागुं शिरवुत्तमं जातवेदसे शिरसि माता ब्रह्मभूर्भुवस्सु वरो अपानाय नमः मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितं मानो वदेप्यतरं मोतमातरं प्रियामानस्तनुवो रुद्ररीरिषः ऊर्भ्यां नमः एष ते रुद्रभागस्तञ्जुजस्वतेनावसेन परो मूजवतो ते ह्यवत तदन्वापिनाकहस्तकृत्तिवासाः जानुभ्यां नमः सगुं श्रेष्ठस्य सोमपा बाहुषद्यो ऊर्ध्वधन्वा प्रतिहिता विरस्ता बृहस्पते परिदीया रथेन रक्षोहामित्रागुम् अपवादमानः जङ्गाभ्या नमः विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं च यतो सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु गुल्पाभ्या नमः ये पथां पतिरक्षय ऐलवृदा युव्युतः तेषागुं सहस्रयोजने वधन्वानि तन्मसि पादाभ्या नमः अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषको अहीगुश्च सर्वान् जम्बयन् सर्वाश्च यातु धान्यः कवचाय नमः नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च उपकवचाय नमः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः नेत्रत्रयाय वौषटो प्रमुञ्च धन्वनस्त्वमुभयोरात्नियोर्ज्यां याश्च ते हस्तैषवपराता भगवो वपा अस्त्राय पटो ययेतावन्तश्च भूयागुं सश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वदन्वानि तन्मसि इति दिग्बन्धः ओं नमो भगवते रुद्रायेत नमस्कारान्यसेतु ओं मूर्ध्यै नमः नं नासिकायै नमः मों ललाटाय नमः भं मुखाय नमः गं कण्ठाय नमः वं हृदयाय नमः तें दक्षिणहस्ताय नमः रुं वामहस्ताय नमः द्राम्नाभ्यै नमः यं पादाभ्या नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः पादाभ्या नमः
वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः ऊरुभ्या नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः हृदयाय नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयातु मुखाय नमः ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो मूर्ध्न्यै नमः अस्य श्रीहंसगायत्री स्तोत्रमहामन्त्रस्य आत्मा ऋषिः परमात्मा देवता अव्यक्तगायत्री छन्दः हंसगायत्री प्रसादसिद्ध्यद्दे हंसगायत्री जपे विनियोगः हंसाम् अंगुष्ठाभ्य नमः हंसीं तर्जनीभ्य नमः हंसों मध्यमाभ्य नमः हंसैं अनामिकाभ्य नमः हंसौं कनिष्ठिकाभ्य नमः हंसः करतलकरपृष्ठाभ्य नमः हंसां हृदयाय नमः हंसीं शिरसे स्वाहा हंसों शिखायै वषटों हंसैं कवचाय हुं हंसौं नेत्रत्रयाय वौषटों हंसहस्त्राय पटों ॐ भूर्भुवस्वरोमिति दिग्बन्धः गमागमस्तं गमनादिशून्यं चिद्रूपदीपं तिमिरापहारं पश्यामि ते सर्वजनान्तरस्तन्नमामि हंसं परमात्मरूपं देहो देवालयप्रोक्तो जीवो देवः सनातनः यदेतज्ञानर्माल्यं सोऽहं भावेन पूजयेतु हंस हंसः परमहंसः सोऽहं हंसः सोऽहं हंसः हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयातु हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयातु हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयातु हंस हंसेति यो ब्रूयाद्धंसो नाम सदाशिवः एवं न्यासविधिं कृत्वा ततः सम्पुटमारभेत् ॐ भूर्भुवस्सुवः ॐ त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुहवगुं सोरमिन्द्रम् उवेणुचक्रं पुरोहोतमिन्द्रगस्वस्ति नो मघवादात्विन्द्रः ॐ नमो भगवते रुद्राय ॐ पूर्वदिग्भागे इन्द्राय नमः ॐ भूर्भुवस्सुवः ॐ नं त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वयाशेष्ठाः यजिष्ठो वह्नितमस्सोऽशुषाणो विश्वाद्वेषा गुंसि प्रमुग्ध्यस्मत् ॐ नमो भगवते रुद्राय नम ॐ आग्नेयदिग्भागे अग्नये नमः ॐ भूर्भुवस्सुवः ॐ स्वगन्नपन्थामभयं कृणोतु यस्मिन् नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यसिञ्चन्त देवाः तदस्य चित्रगुं हविषाय जामा ॐ नमो भगवते रुद्राय ॐ दक्षिणदिग्भागे यमाय नमः ॐ भूर्भुवस्सुवः ॐ भं असुन्वन्तमयजमानमिच्छस्तेन स्येत्यान्तस्करस्यान्वेषीम् अन्यमस्मदिच्च सातयित्या नमो देवि निरुते तुभ्यमस्तु ॐ नमो भगवते रुद्राय भं ॐ निरुतदिग्भागे निरुतये नमः ॐ भूर्भुवस्सुवः ॐ गं तत्त्वायामि ब्रह्मणा वन्दमानस्तदा आस्ते यजमानो हविर्भिः अहेडमानो वरुणेह बोद्धृसुगुं समान आयुप्रमोषीः ॐ नमो भगवते रुद्राय गं ॐ पश्चिमदिग्भागे वरुणाय नमः ॐ भूर्भुवस्सुवः ॐ वं आनो नियुद्भिस्यतनीभिरध्वरं सहस्रनीभिरुपयाहि यज्ञं वायो अस्मिन् हविषि मातयस्व यूयं पात स्वस्तिभिः सदा नः ॐ नमो भगवते रुद्राय वं ॐ वायुवदिग्भागे वायवे नमः ॐ भूर्भुवस्सुवः ॐ ते द्वयगुं सोमौ व्रते तव मनस्तनोषु बिभ्रतः प्रजावन्तो अशीमहि इन्द्राणी देवी सुभगा सुपत्नीं ॐ नमो भगवते रुद्राय तें ॐ उत्तरदिग्भागे कुबेराय नमः ॐ भूर्भुवस्सुवः ॐ रुं तमीश आनञ्जगतस्तस्तु सस्पतिं धियं जन्ममवसे हूमये वयं पूषाणो यदा वेदसामसद्रुधे
रक्षिता पायुरदब्धस्वस्तये ॐ नमो भगवते रुद्राय ॐ ईशान्यदिग्भागे ईशानाय नमः ॐ भूर्भुवस्सुवः ॐ द्राम् अस्मे रुद्रामेहना पर्वतासो उत्तरहत्ये बरहूतौ सजोषाः यः संसते स्तुवते धायि वज्र इन्द्रज्येष्ठा अस्माम् अवन्तु देवाः ॐ नमो भगवते रुद्राय द्राम् ॐ ऊर्ध्वदिग्भागे आकाशाय नमः ॐ भूर्भुवस्सुवः ॐ यं स्योना पृथिविभवा वृक्षरा निवेशनीं यच्चानः शर्मसप्रदाः ॐ नमो भगवते रुद्राय यं ॐ अधोदिग्भागे पृथिव्यै नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुहवगुं सोरमिन्द्रं हुवेनुचक्रं पुरहोतमिन्द्रगुस्वस्ति नो मघवादात्विन्द्रः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ॐ पूर्वदिग्भागे ललाटस्थाने इन्द्राय नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वयाशेष्ठाः यजिष्ठो वह्नितमस्सो शुशानो विश्वाद्वेषागुंसि प्रमुग्ध्यस्मत् नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ॐ आग्नेयदिग्भागे नेत्रस्थाने अग्नये नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च सुकन्नः पन्थामभयं कृणोतु यस्मिन्नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रगुं हविषाय जामां नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ॐ दक्षिणदिग्भागे कर्णस्थाने यमाय नमः ॐ भूर्भुवस्सुवः ॐ भं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च असुन्वन्तमयजमानमिच्छस्तेन स्येत्यान्तस्करस्यान्वेषीम् अन्यमस्मदिच्च सातयित्या नमो देवृरुते तुभ्यमस्तु नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय भं ॐ निरुद्दिग्भागे मुखस्थाने निरुतये नमः ॐ भूर्भुवस्सुवः ॐ गं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च तत्त्वायामि ब्रह्मणा वन्दमानस्तदा स आस्ते यजमानो हविर्भिः अहेडमानो वरुणेह बोधृसुगुं समान आयुप्रमोषीः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय गं ॐ पश्चिमदिग्भागे बाहुस्थाने वरुणाय नमः ॐ भूर्भुवस्सुवः ॐ वं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च आनो नियुद्भ्यस्यतिनीभिरद्भरं सहस्रनीभिरुपयाहि यज्ञं वायो अस्मिन् हविषि मादयस्व यूयं पात स्वस्तिभिः सदा नः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय वं ॐ वायवदिग्भागे नासिकास्थाने वायवे नमः ॐ भूर्भुवस्सुवः ॐ ते नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च वयगुं सोमव्रते तव मनस्तनोष बिभ्रतः प्रजावन्तो असीमहि इन्द्राणी देवी सुभगा सुपत्नी नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय तें ॐ उत्तरदिग्भागे जठरस्थाने कुबेराय नमः ॐ भूर्भुवस्सुवः ॐ ऋं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च
तमीश आनन् जगतस्तस्तु शश्पतिं धियं जन्ममवसे होमये वयं पोषाणो यदा वेदसामसद्रुधे रक्षिता पायुरदब्धस्वस्तये नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय रुं ॐ ईशान्यदिग्भागे नाभिस्थाने ईशानाय नमः ॐ भूर्भुवस्सुवः ॐ द्रां नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च अस्मे रुद्रामेहना पर्वतासो वुत्रहत्ये वरहूतौ शजोषाः यः संसते स्तुवते धायि वज्र इन्द्रज्येष्ठा अस्मा भवन्तु देवाः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय द्रां ॐ ऊर्ध्वदिग्भागे मूर्धस्थाने आकाशाय नमः ॐ भूर्भुवस्सुवः ॐ यं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च स्योना पृथिवीभवानृक्षरा निवेशनीं यच्छानः सर्मसप्रदाः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय यं ॐ अधोदिग्भागे पादस्थाने पृथिव्यै नमः ॐ भूर्भुवस्सुवः ॐ अं विभुरसि प्रवाहनो रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों शिखास्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ आं वह्निरसि हव्यवाहनो रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों शिरसस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ इं स्वात्रोऽसि प्रसेता रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय इं ॐ भूर्भुवस्सुवरो मूर्ध्यस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ईं दुदोषि विश्ववेदा रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ईं ॐ भूर्भुवस्सुवरो ललाटस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ उसिगसि कवि रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरो नेत्रस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ अङ्गारिरसि बम्बारी रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों कर्णस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ रुं अवस्युरसि दुवर्स्वान् रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय रुं ॐ भूर्भुवस्सुवरो मुखस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ रूं चन्द्यूरसि मार्जालीयो रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय रूं ॐ भूर्भुवस्सुवरों कण्ठस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ लृं सम्राडसुकृचाणो रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय लृं ॐ भूर्भुवस्सुवरों बाहुस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ लृं परिषद्ध्योचि पवमानो रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय लृं ॐ भूर्भुवस्सुवरो हृदयस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ यें पृथक्वासिनवस्वा रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ऐं ॐ भूर्भुवस्सुवरों नाभिस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ऐं असंमृष्टोऽसि हव्यसूदो रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ऐं ॐ भूर्भुवस्सुवरों कटिस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ऋतधामासि सुवर्ज्योति रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय
ఓం ఓం భూర్భువస్సువరో ఊరుస్థానే రుద్రాయ నమః ఓం భూర్భువస్సువః ఓం ఔం బ్రహ్మజ్యోతిరసవద్దామా రౌద్రేణానీకేన పాహి మా ఆగ్నే పిప్రుహి మా మాహి గుంసీః ఓం నమో భగవతే రుద్రాయ ఔం ఓం భూర్భువస్సువరోం జానుస్థానే రుద్రాయ నమః ఓం భూర్భువస్సువః ఓం అం అజో ఓస్యేకపాత్రౌద్రేణానీకేన పాహి మా ఆగ్నే పిప్రుహి మా మాహి గుంసీః ఓం నమో భగవతే రుద్రాయ ఓం భూర్భువస్సువరోం జంగాస్థానే రుద్రాయ నమః ఓం భూర్భువస్సువః ఓం అహ అహిరసి బుద్ధ్నయో రౌద్రేణానీకేన పాహి మా ఆగ్నే పిప్రుహి మా మాహి గుంసీః ఓం నమో భగవతే రుద్రాయ అహ ఓం భూర్భువస్సువరోం పాదస్థానే రుద్రాయ నమః త్వగస్తిగతై సర్వపాపై ప్రముచ్యతే సర్వభూతేష్వపరాజితో భవతి తతో భూత ప్రేత పిశాచ బద్ధ బ్రహ్మ రాక్షస యక్ష యమదూత శాకిని డాకిని అగ్నిసర్పస్వాపద శత్రు తస్కర జ్వరాద్యుపద్రవ జోపఘాతా సర్వే జ్వలంతం పశ్యంతు మాం రక్షంతు యజమానం రక్షంతు సకుటుంబానాం రక్షంతు సర్వాన్ మహాజనాన్ రక్షంతు మనోజ్యోతిర్జుషదామాజ్యం విచ్ఛిన్నై యజ్ఞగుం సమిమం దదాతు యా ఇష్టా వససో నిముషస్సతాః సందధామి హవిషా ఘృతేన గుహ్యాహి నమః అపో ఓదగ్నిః సమిధా జనానాం ప్రతిదేనుమివాయతి ముషాసం యహ్వా ఇవ ప్రవయాముజ్జిహానా ప్రభానవస్య స్రతేనాకమచ్చ నాభ్యై నమః అగ్నిర్మూర్ధా దివః కకుత్పతి పృథివ్యా అయం అపాగుం రేతాగుం స జన్మతి హృదయాయ నమః మూర్ధానందివో అరతిం పృథివ్యా వై ఈశ్వానరమృతాయ జాతమగ్నిం కవిగుం సమ్రాజమదితిం జనానామాసన్నాపాత్రం జనయంత దేవాః కంఠాయ నమః మర్మాణి తే వర్మభిశ్చాదయామి సోమస్త్వా రాజామృతేనాభివస్తాం ఉరోర్వర్యో వరివస్తే అస్తు చయంతం త్వామనుమదంతు దేవాః ముఖాయ నమః జాతవేదా యది వా పావకోసి వైశ్వానరో యది వా వైద్యుతోసి సంప్రజాభ్యో యజమానాయ లోకం ఓర్జం పుష్టిం దదదభ్యావృస్వా శిరసే నమః బ్రహ్మ ఆత్మన్ వద సృజతాం తదకామయతాం సమాత్మనా పద్యేతి ఆత్మన్నాత్మన్ యత్యామంత్రయతాం తస్మై దశమగుంహూత ప్రత్యశృణోతు సదశహూతో భవతు దశహూతో హవైనామైషః తం వా ఏతం దశహూతగుం సంతం దశహూతేత్యాశక్షతే పరోక్షేణ పరోక్షప్రియాయ వహి దేవాః ఆత్మన్నాత్మన్ యత్యామంత్రయతాం తస్మై సప్తమగుంహూత ప్రత్యశృణోతు స సప్తహూతో భవతు సప్తహూతో హవైనామైషః తం వా ఏతగుం సప్తహూతగుం సంతం సప్తహూతేత్యాశక్షతే పరోక్షేణ పరోక్షప్రియాయ వహి దేవాః ఆత్మన్నాత్మన్ యత్యామంత్రయతాం తస్మై షష్టగుంహూత ప్రత్యశృణోతు షడ్ఢూతో భవతు షడ్ఢూతో హవైనామైషః తం వా ఏతగుం షడ్ఢూతగుం సంతం షడ్ఢూతేత్యాశిక్షతే పరోక్షేణ పరోక్షప్రియాయ వహి దేవాః ఆత్మన్నాత్మన్ యత్యామంత్రయతాం తస్మై పంచమగుంహూత ప్రత్యశృణోతు స పంచహూతో భవతు పంచహూతో హవైనామైషః తం వా ఏతం పంచహూతగుం సంతం పంచహూతేత్యాశిక్షతే పరోక్షేణ పరోక్షప్రియాయ వహి దేవాః ఆత్మన్నాత్మన్ యత్యామంత్రయతాం తస్మై చతుర్దగుంహూత ప్రత్యశృణోతు స చతుర్హూతో భవతు చతుర్హూతో హవైనామైషః తం వా ఏతం చతుర్హూతగుం సంతం చతుర్హూతేత్యాశిక్షతే పరోక్షేణ పరోక్షప్రియాయ వహి దేవాః తమబ్రవీతు త్వం వై మే నేదిష్టగుంహూత ప్రత్యశ్రౌషీః త్వయైనానాఖ్యాతారయితి తస్మాన్ను హైనాగుశ్చతుర్హూతారయిత్యాశక్షతే తస్మా ఆశశ్రూష పుత్రానాగుంహృదతమః నేదిష్టో హృదతమః నేదిష్టో బ్రహ్మణో భవతి య ఏవం వేద ఆత్మనే నమః येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वं येन यज्ञस्त्रायते सप्तहोता तन्मे मनस्सिव सङ्कल्पमस्तु
येन कर्माणि प्रचरन्ति धीरा यतो वाचा मनसा चारुयन्ति यः संयतमनुसयन्ति प्राणस्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपशो मनीषिणो यज्ञे कृण्वन्ति विददेषु धीराः यदपूर्वै यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो दजश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरुते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु सुसारदिरस्वानि वयन्मनुष्यान्ये नीयते विसुभिर्वाजिन इव हृत्प्रतिष्ठं यदजिरञ्जिविष्टं तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् रसस्सामयजोगुंसि यस्मिन् प्रतिष्ठारदनाभाविवाराः यस्मग्गश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यदत्तषष्टन्ति शतगुं सुवीरै यज्ञस्य गुह्यन्नवनाभमाय्यं दश पञ्चत्रिगुंशतै यत्परञ्च तन्मे मनः शिवसङ्कल्पमस्तु यज्जाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तदैवैति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येनेदं विश्वं जगतो बभूव ये देवापि महतो जातवेदाः तदेवाग्निस्तमसो ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु ये नद्यौ पृथिवी चान्तरिक्षं च ये पर्वता प्रदिशो दिशश्च येनेदं जगद्व्याप्तं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु ये मनोहृदये च देवा ये दिव्या आपो ये सूर्यरश्मिः ते श्रोत्रे चक्षुषि सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यत् सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु एकाश दशशतं च सहस्रं चायुतं च नियुतं च प्रयुतं च अद्भुतं च न्यद्भुतं च तन्मे मनः शिवसङ्कल्पमस्तु ये पञ्चदशशतगुं सहस्रमयुतं यद्भुतं च ते अग्निचित्तेष्टकाष्टगुं शरीरं तन्मे मनः शिवसङ्कल्पमस्तु वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् यस्य योनिं परिपश्यन्ति धीरास्तन्मे मनः शिवसङ्कल्पमस्तु यस्त्यैतं धीरा आपुनन्ति कवयो ब्रह्माणमेतं त्वा वृणुतमिन्दुं स्थावरं जङ्गमं द्यौराकाशं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं चैव यत्पराश्चैव यत्परात् परतो ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरो ब्रह्मा तत्परात् परतो हरिः तत्परात् परतो दीशस्तन्मे मनः शिवसङ्कल्पमस्तु या वेदादिषु गायत्री सर्वव्यापी महेश्वरी ऋग्यः सामादर्वैश्च तन्मे मनः शिवसङ्कल्पमस्तु यो वै देवं महादेवं प्रयतः प्रणवः शुचिः यः सर्वे सर्ववेदैश्च तन्मे मनः शिवसङ्कल्पमस्तु प्रयतः प्रणवोङ्कारं प्रणवं पुरुषोत्तमम् ओङ्कारं प्रणवात्मानं तन्मे मनः शिवसङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते एह्यज ईश्वरः अकायो निर्गुणो ह्यात्मा तन्मे मनः शिवसङ्कल्पमस्तु गोविर्जुष्टन्तनेन ह्यायुषा च बलेन च प्रजया पशुभिः पुष्कराक्षं तन्मे मनः शिवसङ्कल्पमस्तु त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् तन्मे मनः शिवसङ्कल्पमस्तु कैलासशिखरे रम्ये शङ्करस्य शिवालये देवतास्तत्र मोदन्ते तन्मे मनः शिवसङ्कल्पमस्तु कैलासिकरावासं हिमवद्गिरिकन्यकां नीलकण्ठं त्रिनेत्रं च तन्मे मनः शिवसङ्कल्पमस्तु विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्तवत विश्वतस्पातु सम्बाहुभ्यान्नमति सम्पत्रयत्रयद्या वा पृथिवी जनयन् देव एकस्तन्मे मनः शिवसङ्कल्पमस्तु चतुरो वेदानधीयेत सर्वशास्त्रवयं विदुः इतिहासपुराणान् तन्मे मनः शिवसङ्कल्पमस्तु मानस्तोकेतनये मान आयुषिमानो गोषुमानो अश्वेषु रीरिचः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विदेमते तन्मे मनः शिवसङ्कल्पमस्तु मानस्तोकेतनये मान आयुषिमानो गोषुमानो अश्वेषु रीरिचः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते तन्मे मनः शिवसङ्कल्पमस्तु मानो महान्तमुतमानो अर्भकं मानमुक्षन्तमुतमानवुक्षितं
मानोपदे पितरं मोतमातरं प्रिया मानस्तनुवो रुद्रश तन्मे मनः शिव संकल्पमस्तु ऋतकुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमस्तन्मे मनः शिव संकल्पमस्तु कद्रुद्राय प्रचेतसे मीरुष्टमाय तव्यसे ओचे मचन्तमगुं हृदे सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु तन्मे मनः शिव संकल्पमस्तु ब्रह्मज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुसो वेन आवह सबुद्निजा उपमा अस्य विष्टा सतश्च योनिमशतश्च विवह तन्मे मनः शिव संकल्पमस्तु यप्राणतो निमिषतो महित्वैकयद्राजा जगतो बभूव य ईशे अस्य द्विपदः कस्मै देवाय हविषा विदेम तन्मे मनः शिव संकल्पमस्तु य आत्मदा बलदा यस्य विश्व उपासते प्रशिषय्यस्य देवाः यस्य छायावृतै यस्य मृत्युः कस्मै देवाय हविषा विदेम तन्मे मनः शिव संकल्पमस्तु यो रुद्रो अग्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनः शिव संकल्पमस्तु गन्धद्वारान्तरादर्शा नित्यपुष्टाङ्करीषिणी ईश्वरयुगुं सर्वभूतानां तापयोपह्वये श्रियं तन्मे मनः शिव संकल्पमस्तु नमकञ्चमकञ्चैव पुरुषोक्तञ्च यद्विदुः महादेवं च तत्तुल्यं तन्मे मनः शिव संकल्पमस्तु यदगुं शिव संकल्पगुं सदा ध्यायन्ति ब्राह्मणाः ते परं मोक्षं गमिष्यन्ति तन्मे मनः शिव संकल्पमस्तु ॐ नमो भगवते रुद्राय शिव संकल्पगुं हृदयाय नमः सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपादं स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष ये वेदगुं सर्वं यद्भूतैयच्च भव्यम् उतामृतस्येषाणः यदन्नेनातिरोहति एतावानस्य महिमा अतो जायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वोदयत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वङ्ग्यक्रामतो शासनानसने अभि तस्माद्विराड जायत विराजो अधिपूरुषः स जातो अत्यरिष्यत पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्वत वसन्तो अस्यासीदाज्यं ग्रीष्मयध्वस्य रद्धविः सप्तास्यासन् परिधयः त्रिसप्तसमिदकृताः देवायज्ञं तन्वानाः अपद्नन् पुरुषं पशुम् तैयज्ञं वरेषि प्रोक्षन्नो पुरुषं जातमग्रतः तेन देवा अयजन्तां साध्या ऋषयश्च ये तस्मादिज्ञाः सर्वहुतः संवृतं वृषदाज्यं पशुकुस्ताकुश्चक्रे वायुव्यान् आरण्यान् ग्राम्याश्च ये तस्मादिज्ञाः सर्वहुतः वृषः सामानि जज्ञिरे चन्दागुं च जज्ञिरे तस्मात् यजुस्तस्मादजायतां तस्मादस्वा अजायन्ताम् एके चोभयादतः गावो हजज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं व्यदधुः कथिताव्यकल्पयन् मुखं किमस्य कौ बाहु कावूरूपाधा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरू तदस्य द्वैस्यः पद्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुखादिन्दश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोऽध्यौ समवर्ततां पद्भ्यां भूमिर्दिशस्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्यमुदा जहारां चक्रप्रविद्वान् प्रदिशश्च तस्रहां तमेवं विद्वानमृतः भवति नान्यपन्थ अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेह नाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः ॐ नमो भगवते रुद्राय पुरुषोक्तगुं शिरसे स्वाहा
अद्य सम्भूत पृथिवीरसाच्च विश्वकर्मणः संवर्तताधीं तस्य त्वष्ठा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं यद्वानमृतः भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चर्यगर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यः तपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन्नं यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा अशन्वसे ह्रीश्चते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनव्यात्तम् इष्टं मनिषाणाम् अमुं मनिषाणां सर्वं मनिषाणाम् ॐ नमो भगवते रुद्राय उत्तरनारायणगुं शिखायै वषट् आशुस्सिसानो वृषभो न युध्नो घनागणः क्षोभनरुसर्षणीनां संक्रन्दनो निमिष एकवीरश्शतगुंसेन अजयः साकमिन्द्रः संक्रन्दनेन निमिषेण जिष्णुना युत्कारेण दुश्यवनेन दृष्णुना तदिन्द्रेण जयतथः सह द्वैयुधो नरैषुहस्तेन वृष्णा सैषुहस्तैः सनिसङ्गिभिर्वसे सृग्स्रष्टा सयुध इन्द्रो गणेन सगुं सृष्टस्य सोमपा बाहुषद्योर्ध्वधन्वा प्रतिहिताभिरस्ता बृहस्पते परिधीया रथेन रक्षोहामित्रागुम् अपबाधमानः प्रभञ्जन् सेना आप्रमृणो युधा जयन्नस्माकमेध्यवितारधानां गोत्रभिदं गोविदं वज्रबाहुं जयन्तमग्नप्रमुणन्तमोजसा यमगुं स जाता अनुवीरयध्वमिन्द्रगुं सकायोऽनुसगुं रबद्धम् बलविज्ञायस्तविरप्रवीरः सहस्वान् वाजी सह मानवुग्रह अभिवीरो अभिसत्त्वा सहोजा जैत्रमिन्द्रतमातिष्ठगोवितु अभिगोत्राणि सहसा गाहमानो दायो वीरस्य तमन्युरिन्द्रः दुश्चवनपृतनाषाढयुध्यो अस्माकगुंसेन अवतु प्रयुस्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञपुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो यन्पग्रे इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानामरुतागुं शब्दवुग्रं महामनसां भुवनच्चवाणां घोषो देवानां जयतामुदस्तात् अस्माकमिन्दः समृतेषु तुदे स्वस्माकय्या इषवस्ताचयन्तु अस्माकं वीरा उत्तरे भवन्तस्मानुदेवा अवताहवेषु उद्दर्शय मघवन्नायुधानि सत्तनां मामकानां महागुंसीम् उद्वृत्रहन् वाजिनान् युद्रदानां जयता मेतु घोषः उपप्रेत जयता नरस्थिरा वस्सन्तु बाहवः इन्द्रो वस्यर्म यच्छत्वना दृश्या यदा सदा अवसृष्टा परापतसरव्ये ब्रह्मसगुंसिता गच्छामित्रान् प्रविशमैषान् कञ्चनोच्छिषः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजामृतेनाभिवस्ताम् पुरोर्वर्यो वरिवस्ते अस्तु जयन्तं त्वामनुमदन्तु देवाः यत्र बाणाः सम्पतन्ति कुमारा विशिखा इवाम् इन्द्रो नस्तत्र पुत्रः विश्वः शर्म यच्छतु असुरान जयन्तद प्रतिरदस्या प्रतिरदत्वं यद प्रतिरदं द्वितीयो होतान् वाह प्रत्येव तेन यजमानो भ्रातृव्यां जयत्यदो अनभिजितमेवाभिजयति दशच्चं भवति दश अक्षरा विराट् विराजेमौ लोको विदृता वनयोर्लोकयोर्विदृत्या अदो दश अक्षरा विराडन्नं विराट् विराज्येवान्नाद्ये प्रतिष्ठ्यस्य तदिवं प्रतिष्ठस्य स दिव वा अन्तरिक्षमन्तरिक्षमिवाग्निईद्रमाग्निईध्रे ॐ नमो भगवते रुद्राय आशुस्सुषाणो अप्रतिरथं कवचायहम् प्रतिपूरुषमेककपाला निर्वपत्येकमतिरिक्तय्यावन्तो गृह्य आस्मस्तेभ्यः कमकरं पशूनागुं शर्मासि शर्म यजमानस्य शर्म मे यच्चैक एव रुद्रो न द्वितीया यतस्त आकुस्ते
रुद्रपशुस्तञ्जुषस्त्वेषते रुद्रभागः सहस्रस्राम्बिकया तञ्जुजस्वभेषजङ्गभेष्वाय पुरुषाय भेषमदो अस्मभ्यं भेषजगुं सुभेषजय्यदा सती सुगं मेषाय मेष्या अवाम्बरुद्रमदिमह्यवदेवं त्र्यम्बकं यदा न श्रेयसक्करद्यदानो वश्यसक्करद्यदानः पशुमतक्करद्यदानो व्यवसायया आतो त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वार्कमिव बन्धना मृत्योर्मुक्षीयमामृता आतो एष ते रुद्रभागस्तनुस्वतेनावसेन परो मूजवतो ते ह्यतदन्वापि नाकहस्तकृत्तिवासाः प्रतिपूरुषमेककपाला निर्वपति जाता एव प्रजा रुद्रान् निर्वदयते एकमतिरिक्तं जनिष्यमाणा एव प्रजा रुद्रान् निर्वदयते एककपाला भवन्ति एकदैव रुद्रन् निर्वदयते नाभिघारयति यदभिघारयेतु अन्तरवचारुणगुं रुद्रं कुर्यात् एकोल्मुखेन यन्ति तद्विरुद्रस्य भागधेयम् इमान् दिशयन्ति एषा वै रुद्रस्य दिक् स्वायामेव दिशि रुद्रं निर्वदयते रुद्रो वा अपसुकाय आहुत्यै नातिष्ठताम् असौ ते पसुरिति निर्दिशेद्यन्द्विष्यात् यमेव द्वेष्टि तमस्मै पशुन्निर्दिशति यदि न द्विष्यात् आकुस्ते पसुरुति ब्रूयात् न ग्राम्यान् पशून् हिनस्ति नारण्यान् चतुष्पथे जुहूति एष वा अग्निना षड्वीषो नाम अग्निवत्येव जुहूति मध्यमेन पर्णेन जुहूति सृग्वेषाम् अधो खलु अन्तमेनैव होतव्यम् अन्तत एव रुद्रं निर्वदयते एष ते रुद्रभागः सहस्रस्राम्बिकयेत्याह शरद्वा अस्याम्बिका स्वसां तया वा एष हिनस्ति यगुं हिनस्ति तयैवैनगुं सहसमयति बेहजङ्गव इत्याह यावन्त एव ग्राम्या प्रसवः तेभ्यो बेहजं करोति अवाम्बरुद्रमदिमहीत्याह आशिषमेवैतामासास्ते त्रयम्बकयजामह इत्याह मृत्योर्मुक्षीयमामृतादिति वा वै तदाह उत्किरन्ति भगस्य लेप्सन्ते मूते कृत्वा सजन्ति यदा जनय्यते वसङ्करोति तादृगेव ततो एष ते रुद्रभाग इत्याह निरवत्यै अप्रतीक्षमायन्ति अवः परिषिञ्चति रुद्रस्यान्तरहित्यै प्रवायेते स्माल्लोकाच्यवन्ते ये त्रयम्बकैश्चरन्ति आदित्यञ्चरुं पुनरेत्य निर्वपति यं वा अदितिः अस्यामेव प्रतितिष्ठन्ति बिभ्राट् बृहत् पिबतु सोम्यै यदमद्वायुर्ददद्यज्ञपतावविहृतम् वातजूतो यो अभिरक्षतित्मना प्रजापुपोष पुरुदा आविराजति ओ नमो भगवते रुद्राय प्रतिपूरुषं बिभ्राडिति नेत्रत्रयाय वौषट् त्वमग्ने रुद्रो असुरो महो दिवस्त्वगुं सिद्धो मारुतं पृक्ष ईशिषे त्वं वातैररुणैर्याजचङ्गयस्त्वं पूषा विदतस्पातिनुत्मना अपाशिनुत्मना आवो राजानमध्वरस्य रुद्रगुं होतारगुं सत्ययजगुं रोजस्योः अग्निं पुरातनयुत्नो रचित्ताद्दिरन्यरूपमवसे कृणुध्वम् अग्निर्होता निससादाय जीयानुपस्थे मातुः सुरबाबुलोके युवा कविपुरनिष्ठरुता वा दत्ता कृष्णीनामुतमध्ययुद्धः साध्वीमकर्देववीतिन्नो अद्य यज्ञस्य जिह्वामविदामगुह्याम् स आयुराघा सुरभिर्वसानो भद्रामकर्देवहूतिन्नो अध्याम् अक्रन्ददग्निस्तनयन्निवद्योः क्षामारेरिहद्विरुदः समञ्जन्नं सद्यो जज्ञानो विहीमिद्यो अख्यता रोदसी भानुना भात्यन्तः त्वे वसूनि पूर्वणीकहोतर्दोषावस्तोरेरिदे यज्ञियासः क्षामेव विश्वा भुवनानि यस्मिन् सगुं सौभगानि दधरे पावके तुभ्यन्ता अङ्गिरस्तम विश्वा सुक्षितय पृथक् अग्ने कामाय ये मिरे अस्यामतङ्कमग्ने तवोत्यस्यामरयुगुं रैवः सुवीरम्
अस्यामवाजमपि वाजयन्त्योऽस्यामद्युम्नमजिराजरन्ते श्रेष्ठय्यविष्टभारताग्नेयद्युमन्तमाभरां वसो पुरुस्पृहगुं रयिं सस्वितानस्तन्यतो रोचनस्त अजरेभिर्नाणदद्यर्यविष्ठः यः पावकपुरुतमपुरोनि प्रदोनियग्निरनुयाति भर्वन्नो आयुष्टे विश्वतो दददयमग्निर्वरेण्यः पुनस्ते प्राण आयति परायक्ष्मगुं सुवामिते आयुर्दा अग्नेह विशोषुषाणो घृतप्रतीको घृतयो निरेधीं घृतं पीत्वा मधुचारुगव्यं पितेव पुत्रमभिरक्षितादिमं तस्मै ते प्रतिहर्यते जातवेदो विचर्षणे अग्ने जनामि सृष्टितिं देवस्परिप्रथमं जज्ञे अग्न्यस्मद्वितीयं परिजातवेदाः तृतीयमप्सृमण अजस्समिन्दाणयेनं जरते स्वाधीः सुजपावकवन्द्योऽग्ने बृहद्विरोचसे त्वं घृतेभिराहुतः दृशाणो रुक्मवीर्यावद्यो दुर्दर्शमायुश्रिये रुचाणः अग्निरमृतो अभवद्वयोभिर्यदेनं द्यौरयनयः सुरेताः आयदिते नृपतिञ्चेज आनुः सुशिरेतो निशक्त्यं द्यौरभीके अग्निस्यद्दमनवद्यैयुवानग्स्वादयन् जनयः सोदयच्च स तेजीयसा मनसा त्वोत उत शिक्षस्वपत्यस्य शिक्षोः अग्नेरायोरुतमस्य प्रभूतौ भूयामते सुष्टुतयश्च वस्वः अग्ने सहन्तमाब्रद्युम्नस्य प्रासहारयिं विश्वायच्चर्षणीरभ्यासा वाजेषु सा सहतु तमग्ने पृतना सहगुं रयुगुं सहस्व आभरां त्वगुंषि सत्यो अद्भुतो दाता वाजस्य गोमतः उक्षान्नाय पृषान्नाय सोपृष्ठाय वेदसे सोमैर्विदेयमाग्नये वद्माहि सूनो अस्यद्मसद्वाचक्रे अग्निर्जनसाज्मान्नं सत्वन्नवोर्जसनवोर्जन्धाराजेव चेरवृक्षेक्षेष्यन्तः अग्न आयोगुंसि पवस आसुवोर्जमि सञ्चनः आरे भादस्वदुच्छुनाम् अग्ने पवस्वस्वप अस्मे वच्छस्सु वीर्यं तदत्पोषकुं रयिं मयीम् अग्ने पावकरोषिषा मन्त्रया देवजिह्वया आदेवान् वक्षि यक्षिषां सनपावकदीदिवोऽग्ने देवागुम् इहावहाम् उपयज्ञगुं हविश्चनः अग्निः सुचिव्रततमः सुशिर्विप्रः सुशिखविः सुचिरोचत आहुतः उदग्ने सुचयस्तव शुक्राभ्राजन्त ईरते तव ज्योतिगुष्यच्चयः त्वमग्ने रुद्रो असुरो महो दिवः त्वगुं सद्दो मारुतं वृक्षयीशिसे त्वं वातैररुणैर्यासि शङ्खयः त्वं पूषा विदतः पाशिनुत्मनां देवा देवेषु श्रयध्वं प्रथमा द्वितीयेषु श्रयध्वं द्वितीयास्तृतीयेषु श्रयध्वं तृतीयाश्चतुर्देषु श्रयध्वं चतुर्दा पञ्चमेषु श्रयध्वं पञ्चमा षष्ठेषु श्रयध्वं षष्ठा सप्तमेषु श्रयध्वं सप्तमा अष्टमेषु श्रयध्वं अष्टमा नवमेषु श्रयध्वं नवमा दशमेषु श्रयध्वं दशमा एकादशेषु श्रयध्वं एकादशा द्वादशेषु श्रयध्वं द्वादशास्त्रयोदशेषु श्रयध्वं त्रयोदशा चतुर्देषु श्रयध्वं चतुर्दशा पञ्चदशेषु श्रयध्वं पञ्चदशा षोडशेषु श्रयध्वं षोडशा सप्तदशेषु श्रयध्वं सप्तदशा अष्टादशेषु श्रयध्वं अष्टादशा एकान्नविगुंसेषु श्रयध्वं एकान्नविगुंसा विगुंसेषु श्रयध्वं विगुंसा एकविगुंसेषु श्रयध्वं एकविगुंसा द्वाविगुंसेषु श्रयध्वं द्वाविगुंसास्त्रयो विगुंसेषु श्रयध्वं त्रयो विगुंसा चतुर्विगुंसेषु श्रयध्वं चतुर्विगुंसा पञ्चविगुंसेषु श्रयध्वं पञ्चविगुंसा षड्विगुंसेषु श्रयध्वं षड्विगुंसा सप्तविगुंसेषु श्रयध्वं सप्तविगुंसा अष्टाविगुंसेषु श्रयध्वं अष्टाविगुंसा एकान्नत्रिगुंसेषु श्रयध्वं एकान्नत्रिगुंसास्त्रिगुंसेषु श्रयध्वं त्रिगुंसा एकत्रिगुंसेषु श्रयध्वं एकत्रिगुंसा द्वात्रिगुंसेषु श्रयध्वं
द्वात्रिगुंसास्त्रयस्त्रिगुंसयशसेध्वं देवास्त्रिरेकादशास्त्रस्त्रयस्त्रिगुंसाः उत्तरे भवताम् उत्तरवत्मानवुत्तरसत्त्वानः यत्कामयिदं जुहूमिं तन्मे समृध्यतां वयज्ञस्यामपतयोरयीणाम् ॐ भूर्भुवस्वः स्वाहा ॐ नमो भगवते रुद्राय त्वमग्ने शतरुद्रेयम् इति अस्त्राय पटो ॐ भूर्भुवस्वरोमिति दिग्बन्धः आगुंसः सुषिषद्वसुरन्तरिक्षसद्दोता वेदिशततिधिर्धुरो न सतो नु सद्वरसदुतसब्जोमसदब्जा गोजारुतजा अद्रिजारुतं बृहतो प्रतद्विष्णुस्तवते वीर्यायां मृगो न भीमः कुचरो गिरिष्ठाः यस्योरुषस्त्रिषु विक्रमणेषु अधिक्षयन्ति भुवनानि विश्वा त्रयम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्वक्षीयमाभृतातु तस्सवितुर्वृणीमहे वयं देवस्य भोजनं श्रेष्ठगुं सर्वधातमं तुरम्भगस्य धीमहि विष्णुर्योनिं कल्पयतु त्वष्टा रूपाणि पिगुंसतु आशिञ्चतु प्रजापतिः धाता गर्भं ददातु ते ॐ हिरण्यगर्भः संवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदा धारपृथिवीं द्यामुते मां कस्मै देवाय हविषा विधेमां वरसा नमः ॐ यः प्राणतो निमिषतो महित्वैकयिद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेमां शिरसा नमः ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरसो वेन आवहां सबुद्निया उपमा अस्य विष्टाः सतश्च योनिमशतश्च विवहां दृष्ट्या नमः ॐ महेद्यौ पृथिवी च न यमै यज्ञं मिमिक्षतां पिपृता न भरीमभिः मनसा नमः ॐ उपस्वास्य पृथिवीमुतध्यां पुरुत्रा ते मनुतां विष्टितं जगतो सदुन्दुभे सजोरिन्द्रेण देवैर्दूराद्धवीयो अपसेदशत्रूणो वचसा नमः ॐ अग्नेनय सुपदाराये अस्मान् विश्वानि देववयुनानि विद्वान् युयोद्यस्मज्जुहुराणमेणो भूयिष्ठान्ते नम मुक्तिं विधेमां पद्भ्यां नमः ॐ याते अग्ने रुद्रयातनोस्तया नः पाहि तस्यास्ते स्वाहा याते अग्ने यासया रजासया हरासया तनोर्वरिशिष्टा गह्वरेष्टोऽग्रं वचो अपावदीं त्वेषं वचो अपावदीगुं स्वाहा कराभ्या नमः ॐ यमै यमप्रस्तरमाहि सीदाङ्गिरोभिपितृभिः संविधानः आत्वा मन्त्र आकविशस्तावहं त्वेनाराजन् हविषा मातयस्वां कर्णाभ्या नमः उरसा शिरसा दृष्ट्या मनसा वचसा तथा पद्भ्यां कराभ्यां कर्णाभ्यां प्रणामोस्ताङ्गमुच्यते ॐ शान्तिः शान्तिः शान्तिः।